संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। अहं पठामि, ग्रन्थं पठामि, अहं जानामि, अहं विज्ञानं जानामि, अहं पृच्छामि, अहं यतीन्द्रं पृच्छामि। भवन्तः वदन्तु, कं कं पृच्छन्ति? अहं यतीन्द्रं पृच्छामि। उत्तमम्। अहं सुहासं पृच्छामि। अहं नकुलं पृच्छामि। भवती वदतु। अहं स्वातिं पृच्छामि। अहं रञ्जितां पृच्छामि। वयम् इदानीम् एकम् अभ्यासं कुर्मः। उदाहरणं वदामि। रामः अनन्तं पृच्छति। रामः अनन्तं पृच्छति। बाणचिह्नम् अस्ति। यत्र बाणचिह्नम् अस्ति सः पृच्छति। रामः अनन्तं पृच्छति। वदन्तु। रामः अनन्तं पृच्छति। पुनः वदन्तु। रामः अन्वेषं पृच्छति। रामः अमरं पृच्छति। रामः मालतीं पृच्छति। रामः सुरेशं पृच्छति। रामः गीतां पृच्छति। रामः कां पृच्छति? सर्वे वदन्तु। रामः लतां पृच्छति। रामः रमेशं पृच्छति। रामः रमेशं पृच्छति। उत्तमम्। अनन्तः लतां पृच्छति। लता रमेशं पृच्छति। भारती रमेशं पृच्छति। भारती अमरं पृच्छति। अमरः मालतीं पृच्छति। मालती सुरेशं पृच्छति। गीता सुरेशं पृच्छति। गीता अनन्तं पृच्छति। उत्तम। पृच्छति, पठति, लिखति इत्यादि क्रियापदों के पूर्व में द्वितीया विभक्ति का प्रयोग होता है। अहं गृहतः आगच्छामि। गृहतः आगच्छामि। गृहं गृहतः। अहं विदेशतः आगच्छामि। विदेशः विदेशतः। विद्यालयः विद्यालयतः। आपणः आपणतः। वित्तकोशः वित्तकोशतः। मार्गः मार्गतः। कार्यालयः कार्यालयतः। हिमालयः हिमालयतः। वृक्षः वृक्षतः। वाटिका वाटिकातः। सञ्चिका सञ्चिकातः। स्थालिका स्थालिकातः। नदी नदीतः। लेखनी लेखनीतः। कूपी कूपीतः। मंदिरं मन्दिरतः। पुष्पं पुष्पतः। समीचीनम्। पेटिका पेटिका अस्ति। एषा का? पेटिका। उपनेत्रम् अस्ति। अहं पेटिकातः उपनेत्रं स्वीकरोमि। पेटिकातः उपनेत्रं स्वीकरोमि। कूप्यां जलमस्ति। कूप्यां किम् अस्ति? कूप्यां जलमस्ति। चषकः अस्ति। अहं कूपीतः जलं स्वीकरोमि। कूपीतः जलं स्वीकरोमि। कूपी
अहं सञ्चिकातः पत्रं स्वीकरोमि। सञ्चिकातः पत्रं स्वीकरोमि। सञ्चिका सञ्चिकातः। शारदातः लेखनीं स्वीकरोमि। शारदा शारदातः। भवन्तः वदन्तु कुतः किं स्वीकरोति? अहं यतीन्द्रतः करवस्त्रकं स्वीकरोमि। करवस्त्रं स्वीकरोमि। अहं यतीन्द्रतः करवस्त्रं स्वीकरोमि। उत्तमम्। अहं कुशातः लेखनीं स्वीकरोमि। कोशतः वदतु। अहं कोशतः लेखनीं स्वीकरोमि। उत्तमम्। अहं शारदातः पुस्तकं स्वीकरोमि। उत्तमम्। अहं सुहासतः करवस्त्रं स्वीकरोमि। पुनः वदतु। अहं सुहासतः करवस्त्रं स्वीकरोमि। उत्तमम्। अहम् आनयामि। वित्तकोशतः धनम् आनयामि। नदीतः जलम् आनयामि। वदन्तु भवन्तः कुतः किम् आनयन्ति? यतीन्द्रः वदतु। अहम् अरण्यतः फलम् आनयामि। उत्तमम्। अहम् आपणतः पुस्तकम् आनयामि। पुनः वदतु। अहम् आपणतः पुस्तकम् आनयामि। उत्तमम्। अहं विपणितः घटीम् आनयामि। उत्तमम्। अहं शालातः पुस्तकम् आनयामि। शालातः। पुनः वदतु। अहं शालातः पुस्तकम् आनयामि। अहं विद्यालयतः सुधाखण्डम् आनयामि। अहं वाटिकातः पुष्पम् आनयामि। उत्तमम्। अहम् उत्तरं वदामि, भवन्तः प्रश्नं कुर्वन्तु। गङ्गा हिमालयतः प्रवहति। गङ्गा कुतः प्रवहति? पृच्छन्तु। रामः विद्यालयतः आगच्छति। रामः कुतः आगच्छति? गीता विपणितः गच्छति। गीता कुतः गच्छति? सीता अरण्यतः आगच्छति। सीता कुतः आगच्छति? उत्तमम्। गङ्गा हिमालयतः प्रवहति। गङ्गा कुतः प्रवहति? गङ्गा कुतः प्रवहति? प्रश्नं कुर्वन्तु। गङ्गा हिमालयतः प्रवहति। गङ्गा कुतः प्रवहति? रामः विद्यालयतः आगच्छति। रामः कुतः आगच्छति? सीता अरण्यतः गच्छति। सीता कुतः गच्छति? लता विपणितः आगच्छति। लता कुतः आगच्छति? लता विपणितः आगच्छति। लता कुतः आगच्छति? फलं वृक्षतः पतति। फलं कुतः पतति? पुनः पृच्छन्तु। फलं कुतः पतति? न फलं न फलं वदन्तु। फलं फलं वृक्षतः पतति। फलं कुतः पतति? रामः अरण्यतः नयति। रामः कुतः नयति? बाबूलालः वित्तकोशतः आगच्छति। बाहुलालः कुतः आगच्छति? वाहनं मार्गतः पतति। वाहनं कुतः पतति? पिछले पाठ से हमने ये जाना है कि जब किसी शब्द के अंत में तह जोड़ दिया जाए तब वह शब्द पंचमी विभक्ति का अर्थ देता है। अहं गच्छामि। अहम् आपणं गच्छामि। आपणतः मन्दिरं गच्छामि। मन्दिरतः वित्तकोशं गच्छामि। वित्तकोशतः विपणिं गच्छामि। विपणितः गृहम् आगच्छामि। भवन्तः वदन्तु कुतः कुत्र गच्छन्ति? वदन्ति वा? वदतु। आदित्यः वदतु।
अहं विद्यालयं गच्छामि, विद्यालयतः मन्दिरं गच्छामि, मन्दिरतः आपणं गच्छामि, आपणतः गृहम् आगच्छामि। उत्तमम्। अहं विद्यालयं गच्छामि, विद्यालयतः हिमालय गच्छामि, हिमालयतः गृहम् आगच्छामि। उत्तमम्। अहं मन्दिरं गच्छामि, मन्दिरतः मृगालयं गच्छामि, मृगालयतः विद्यालयं गच्छामि, विद्यालयतः पुनः गृहम् आगच्छामि। उत्तमम्। अहं विद्यालयं गच्छामि, विद्यालयतः हिमालयं गच्छामि, हिमालयतः स्वर्गं गच्छामि, स्वर्गतः पुनः गृहम् आगच्छामि। उत्तमम्। रमानन्दः अस्ति। रमानन्दः प्रवासं करोति। सः कुतः कुत्र गच्छति इत्यस्मिन् विषये वयम् एकम् अभ्यासं कुर्मः। रमानन्दः लक्नो गच्छति। रमानन्दः कुत्र गच्छति? रमानन्दः लक्नौ गच्छति, लक्नौतः नागपुरं गच्छति, नागपुरतः बेङ्गलूरु गच्छति, बेङ्गलूरुतः चेन्नै गच्छति, चेन्नैतः रामेश्वरं गच्छति, रामेश्वरतः अहमदाबादं गच्छति, अहमदाबादं गच्छति। वदन्तु। अहमदाबादं गच्छति, अहमदाबादतः लखनौ गच्छति। उत्तमम्। अहं पठामि। अहं ज्ञानार्थं पठामि। पिपासा अस्ति। अहं जलं पिबामि। पिपासा निवारणार्थं जलं पिबामि। आनन्दार्थं नृत्यं करोमि। शान्त्यर्थं ध्यानं करोमि। अहं ज्ञानार्थं रामायणं पठामि। भवान् ज्ञानार्थं किं पठति? अहं ज्ञानार्थं रामायणं पठामि। उत्तमम्। अहम् आनन्दार्थं गीतं गायामि। भवान् आनन्दार्थं किं करोति? अहम् आनन्दार्थं नृत्यं करोमि। उत्तमम्। शारदा वदतु, आनन्दार्थं किं करोति? अहम् आनन्दार्थं पश्यामि। पश्यामि। आनन्दार्थं पठति। आनन्दार्थं क्रीडति। आनन्दार्थं क्रीडति। अहं पठनार्थं ग्रन्थालयं गच्छामि। पठनार्थं ग्रन्थालयं गच्छामि। पठनार्थं कुत्र कुत्र गच्छति? अहं पठनार्थं न, प्रमोदः वदतु। पठनार्थं शालां गच्छामि। पठनार्थं ग्रन्थालयं गच्छति। उत्तमम्। पठनार्थं विद्यालयं गच्छामि। औषधार्थम् औषधालयं गच्छति। रमेशः पठनार्थं विद्यालयं गच्छति। पठनार्थं किमर्थं विद्यालयं गच्छति? सर्वे वदन्तु। रमेशः पठनार्थं विद्यालयं गच्छति। किमर्थं विद्यालयं गच्छति? पठनार्थं विद्यालयं गच्छति। पुनः वदन्तु। रमेशः पठनार्थं विद्यालयं गच्छति। उत्तमम्। रमेशः पठनार्थं विद्यालयं गच्छति। अहम् उत्तरं वदामि, भवन्तः प्रश्नं वदन्तु। राधाकृष्णः विद्यालयं गच्छति। राधाकृष्णः पठनार्थं विद्यालयं गच्छति। राधाकृष्णः किमर्थं विद्यालयं गच्छति? राधाकृष्णः किमर्थं विद्यालयं गच्छति? पुनः वदन्तु। राधाकृष्णः किमर्थं विद्यालयं गच्छति? सीता पठनार्थं ग्रन्थालयं गच्छति। सीता किमर्थं ग्रन्थालयं गच्छति? रामः ध्यानार्थं मन्दिरं गच्छति। रामः किमर्थं मन्दिरं गच्छति?
आनंदार्थम दूरदर्शनम पश्यति आनंदार्थम किमर्थं पश्यति आनंदार्थम किमर्थम गच्छति वा न किमर्थम दूरदर्शनं पश्यति किमर्थम दूरदर्शनम पश्यति वदन्तु किमर्थं दूरदर्शनं पश्यति आनंदार्थम दूरदर्शनम पश्यति किमर्थं दूरदर्शनं पश्यति औषधार्थम चिकित्सालयं गच्छति किमर्थं चिकित्सालयः गच्छति फलार्थम उद्यानं गच्छति किमर्थं उद्यानं गच्छति भोजनार्थम उपाहारमन्दिरं गच्छति किमर्थं उपाहारमन्दिरं गच्छति पठनार्थम सखीगृहं गच्छति किमर्थं सखीगृहं गच्छति आनंद के लिए, शांति के लिए, संतोष के लिए इन सबों का प्रश्न किमर्थम शब्द से कर सकते हैं। यतीन्द्रः उत्तिष्ठतु यतीन्द्रः उत्तिष्ठति यतीन्द्रः किं करोति यतीन्द्रः उत्तिष्ठति आदित्यः उत्तिष्ठतु यतीन्द्रः उत्तिष्ठति आदित्यः अपि उत्तिष्ठति यतीन्द्रः उत्तिष्ठति आदित्यः अपि उत्तिष्ठति आदित्य उपविशतु आदित्यः उपविशति यतीन्द्रः अपि उपविशति यत् आदित्यः उपविशति यतीन्द्रः अपि उपविशति श्रीनिके लिखतु शारदा अपि लिखतु श्रीनिका लिखति शारदा अपि लिखति श्रीनिका लिखति शारदा अपि लिखति नाटकं पश्यति चित्रम् अपि पश्यति नाटकं पश्यति चित्रम् अपि पश्यति अहं वाक्यद्वयं वदामि रामः गच्छति कृष्णः गच्छति भवन्तः वदन्तु रामः गच्छति कृष्णः अपि गच्छति वदन्ति वा रामः गच्छति कृष्णः गच्छति रामः गच्छति कृष्णः अपि गच्छति रमेशः उपविशति कृष्णः उपविशति रमेशः उपविशति कृष्णः अपि उपविशति मैं हिंदी जानती हूँ, संस्कृत भी जानती हूँ। यहाँ भी शब्द के स्थान पर अपि शब्द का प्रयोग किया गया है। यतीन्द्र उत्तिष्ठतु आगच्छतु अस्तु आगच्छामि जलं पिबतु अस्तु पिबामि गच्छतु अस्तु गच्छामि भवान् गायति वा अस्तु गायतु पठति संस्कृतं मास्तु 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 अहं ताडयामि अस्तु ताडयतु वदतु अस्तु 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 देवः प्रत्यक्षः भवति सः भवान् पृच्छति अथवा भवती पृच्छति विद्यां ददातु धनं ददातु देवः किं वदति तथास्तु किं वदति तथास्तु अस्तु शब्द का प्रयोग हम स्वीकारात्मक अर्थ में करते हैं, जैसे अस्तु आगच्छामि अस्तु पिबामि वयम् इदानीम् एकं सुभाषितं शृणुमः षट्दोषा पुरुषेणेह हातव्या भूतिमिच्छता निद्रा तन्द्रा भयं क्रोधः आलस्यं दीर्घसूत्रता षड्दोषाः पुरुषेणेह हातव्या भूतिमिच्छता निद्रा तन्द्रा भयं क्रोधः
दीर्घसूत्रता। वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवमस्ति। यः पुरुषः ऐश्वर्यम् इच्छति, समृद्धिम् इच्छति, अभिवृद्धिम् इच्छति, सम्पदम् इच्छति, सः एतान् सर्वान् दोषान् दूरीकुर्यात्। के ते दोषाः? निद्रा। सर्वत्र निद्रा न करणीया। तन्द्रा सर्वदा निद्रावस्थायामेव भवति, तथा न भवेत्। तन्द्रा न भवेत्। भयं सर्वेषु विषयेषु भयं न भवेत्। क्रोधः, कोपः यत्र यत्र आवश्यकता अस्ति तत्र कोपः करणीयः। यत्र कोपस्य आवश्यकता नास्ति तत्र क्रोधः न दर्शनीयः। आलस्यं, वयं तु सर्वदा विद्यार्थिनः एव। जीवने सर्वस्मिन् क्षणे अपि वयं शिक्षणं प्राप्नुमः। अतः अस्मासु कदापि आलस्यं न भवेत्। दीर्घसूत्रता। कार्यम् अद्य करोमि, न श्वः करोमि, परश्वः करोमि, परश्वः सायंकाले करोमि, एवं विलम्बः न भवेत्। अद्यतनकार्यम् अद्य करोमि, इदानीमेव करोमि इति एवं भवेत्। तात्पर्य, कल्याण चाहने वाले पुरुषों के द्वारा निद्रा, तंद्रा, क्रोध, भय, आलस्य और दीर्घ सूत्रता इन 6 दोषों का त्याग कर देना चाहिए। अहम् इदानीम् एकां लघु कथां वदामि। कश्चन आश्रमः, तत्र धौम्यः इति महर्षिः पाठयति स्म। बहु शिष्याः तस्य समीपे पठनार्थम् आगच्छन्ति स्म। एकदा महती वृष्टिः आसीत्। क्षेत्रं सर्वम् अपि जलपूर्णम् आसीत्। जलप्रवाहः आसीत्। धौम्यः शिष्यम् आह्वयति, वदति अपि। शिष्या, कृषिक्षेत्रं सर्वं जलपूर्णमस्ति, सर्वत्र प्रवाहः अस्ति, अतः कुत्रापि जलबन्धः नष्टः स्यात्। भवान् कृषिक्षेत्रं गत्वा तत् निवारयतु इति वदति। शिष्यः कृषिक्षेत्रं गच्छति, सर्वत्र पश्यति। एकत्र जलबन्धः नष्टः अस्ति। शिष्यः चिन्तयति, यत्र जलबन्धः नष्टः अस्ति तत्र मृत्तिकां स्थापयति, किन्तु जलप्रवाहः अधिकः अस्ति इति कारणतः तत् न तिष्ठति। बहु जलं तत्र गच्छति। अतः शिष्यः चिन्तयति, किं करोमि? एवं करोमि इति चिन्तयति। स्वस्य शरीरमेव तत्र स्थापयति, स्वशिरः स्थापयति, जलबन्धं सम्यक् करोति। एवं जलबन्धं सम्यक् कर्तुं स्वशरीरं स्थापयित्वा तत्र जलबन्धस्य समीकरणं करोति। किञ्चित् समयानन्तरं शिष्यः न आगतः। गुरुः चिन्तयति, शिष्यः कुत्र गतः? न आगतः इति चिन्तयित्वा कृषिक्षेत्रं गच्छति, तत्र पश्यति। शिष्यः जलबन्धे
स्वशरीरं स्थापयित्वा शयनं कृतवान् अस्ति। गुरुः तं पश्यति। गुरोः शिष्यं दृष्ट्वा अतीव आनन्दः भवति। सः अतीव सन्तुष्टः, तस्मै ज्ञानं ददाति। सन्तोषेण तम् आलिङ्गति च। एवं स्वशरीरेण जलबन्धं समीकृत्य गुरोः वचनस्य परिपालनं कृतवान्। कर्तव्यं सम्यक् रीत्या समापितवान्। सः एव शिष्यः अस्ति आरुणिः इति। तस्य उद्दालकः इति अपरं नामधेयम् अस्ति। अहो शिष्यस्य कर्तव्यपरता। कथायाः अर्थः ज्ञातः किल? धन्यवादः। नमो नमः। संस्कृत भाषा शिक्षण में आप सबका स्वागत है। नमो नमः। नमो नमः। केचन प्रश्नार्थकाः सन्ति। तत्र 7 प्रसिद्धाः सन्ति। यथा किं वदन्तु? कुत्र? कति? कदा? कुतः? कथं? किमर्थं? किमर्थं? अहम् इदानीम् उत्तरं वदामि। भवन्तः सर्वेपि एतेषाम् अर्थं जानन्ति। अहम् उत्तरं वदामि, भवन्तः प्रश्नं पृच्छन्तु। यथा रामः पुस्तकं पठति। रामः गीता पुस्तकं पठति। लता जलं पिबति। तत् कृष्णफलकं। तत् किं? पुनः वदन्तु। दण्डदीपः तत्र अस्ति। लक्नो उत्तरप्रदेशे अस्ति। मथुरा उत्तरप्रदेशे अस्ति। लालबाग बेंगलुरु नगरे अस्ति। अधिकारी कार्यालये अस्ति। जनः गृहे अस्ति। समीचीनम्। अत्र 9 बालकाः सन्ति। प्रश्नं कुर्वन्तु। 10 दण्डदीपाः सन्ति। मार्गे 9 वाहनानि गच्छन्ति। मम समीपे 10 पुस्तकानि सन्ति।
भवत्याः समीपे उत्तमम्। सूर्योदयः प्रातःकाले भवति, सूर्यास्तः सायंकाले भवति। रामलालः प्रातःकाले कार्यालयं गच्छति, रमेशः 10 विद्यालयं गच्छति। रमेशः कदा विद्यालयं गच्छति? सुधा सायंकाले नृत्याभ्यासं करोति। समीचीनम्। मित्रं विदेशतः आगच्छति, बन्धुः लक्नोतः आगच्छति, सखी चेन्नईतः आगच्छति, गंगा हिमालयतः प्रवहति, प्रकाशः दण्डदीपतः आगच्छति। शिक्षणम् उत्तमम् अस्ति, आरोग्यं समीचीनम् अस्ति, स्वास्थ्यम् उत्तमम् अस्ति। स्वास्थ्यं कथमस्ति? अनिता पठनार्थं विद्यालयं गच्छति। पुनः वदन्तु। राधाकृष्णः औषधार्थं चिकित्सालयं गच्छति। रमा पठनार्थं ग्रन्थालयं गच्छति। सा आनन्दार्थं नृत्यति। गृहिणी भोजनार्थं पाकशालां गच्छति। उत्तमम्। भवन्तः एतेषाम् अर्थं सम्यक् ज्ञातवन्तः। इदानीं भवन्तः मां प्रश्नं पृच्छन्तु, अहम् उत्तरं वदामि। भवत्याः स्वास्थ्यं कथम् अस्ति? मम स्वास्थ्यम् उत्तमम् अस्ति। भवती कुत्र वसति? अहं गिरिनगरे वसामि। भवती कदा पाकं करोति? अहम् 11 पाकं करोमि। भवती कुतः मोदकम् आनयति? अहम् आपणतः मोदकम् आनयामि। भवती किं वदति? अहं वाक्यं वदामि। भवत्याः गृहे कति जनाः सन्ति? मम गृहे 4 जनाः सन्ति। भवती किमर्थं पठति? अहं ज्ञानार्थं पठामि। इदानीं भवत्सु एकः आगच्छतु, अनन्तरं भवन्तः सर्वे तं प्रश्नं पृच्छन्तु। बसवराज उत्तिष्ठतु, भवान् आगच्छतु। इदानीं भवन्तः प्रश्नं पृच्छन्तु, सः उत्तरं वदति। भवान् कदा निद्रां करोमि? न, भवान् कदा निद्रां करोति? पुनः पृच्छतु। भवान् कदा निद्रां करोति? अहं 10 निद्रां करोमि। भवतः गृहे कति जनाः सन्ति? मम गृहे 10 जनाः सन्ति। भवती कुतः आगतवती? भवान् कुतः आगच्छति? भवान् कुतः आगच्छति? अहं मैसूरुतः आगच्छामि। मैसूरुतः वदतु। अहं मैसूरुतः आगच्छामि। भवान्
किं खादति? अहं लड्डुकं खादामि। भवतः अध्ययनं कथं प्रचलति? मम अध्ययनं सम्यक् प्रचलति। भवान् किमर्थं गीतं गायति? अहम् आनन्दार्थं गीतं गायामि। भवान् कुत्र वसति? अहं मैसूरुनगरे वसामि। उत्तमम्। किं, कुत्र, कति, कदा, कुतः, कथम, किमर्थम, ये सब प्रश्नार्थक शब्द हैं। इन शब्दों का प्रयोग करके हम अनेक प्रश्नों का निर्माण कर सकते हैं। मंजुनाथ, उत्तिष्ठतु, आगच्छतु, गच्छतु। मंजुनाथः गच्छति, मंजुनाथः गच्छति। ओ, गृहं गतवान्। मंजुनाथः गतवान्, मंजुनाथः गतवान्। मंजुनाथ, आगच्छतु। हाँ, मंजुनाथः न गतवान्, मंजुनाथः आगतवान्, मंजुनाथः आगतवान्। उपविशतु। मंजुनाथः उपविष्टवान्, मंजुनाथः उपविष्टवान्। उपविशति, उपविष्टवान्। गच्छति, गतवान्। पठति, पठितवान्। पठितवान्। लिखति, करोति, कृतवान्। जलं पिबतु। वेदवती जलं पीतवती, वेदवती जलं पीतवती। अंबिके, उत्तिष्ठतु, आगच्छतु। रामः लिखतु। अंबिका लिखति, अंबिका लिखितवती, अंबिका लिखितवती। गच्छतु, उपविशतु। गच्छति, गतवती, गच्छति, गतवती। आगच्छति, आगतवती। लिखति, लिखितवती। मंजुनाथः गतवान्, मंजुनाथः गतवान्। अंबिका आगतवती, अंबिका आगतवती। अंबिका गतवती, अंबिका गतवती। गतवान्, गतवती। बालकः गतवान्, बालिका गतवती। बालकः पठितवान्, बालिका पठितवती। बालकः क्रीडितवान्, बालिका क्रीडितवती। बालकः उक्तवान्, बालिका उक्तवती। बालकः पृष्टवान्, बालिका पृष्टवती। बालकः स्थापितवान्, बालिका स्थापितवती। अहं पाठं कृतवती। भवान् किं कृतवान्? अहं भोजनं कृतवान्। अहं पाठं पठितवान्। उत्तमम्। अहं चायं पीतवती। अहं ध्यानं कृतवती। अहं पाकं कृतवती। उत्तमम्। इदानीम् एकम् अभ्यासं कुर्मः। अहं पाठं पठामि इति अहं वदामि। भवत्सु कश्चित् अहं पाठं पठितवान् वदति। भवतीषु काचित् अहं पाठं पठितवती इति वदति। उदाहरणम्, अहं वाक्यं वदामि। अहं वाक्यम् उक्तवान्। अहं वाक्यम् उक्तवती। समीचीनम्।
अहं ग्रामं गच्छामि। अहं ग्रामं गतवान्। उत्तमम्। अहं काव्यं लिखामि। अहं काव्यं लिखितवान्। उत्तमम्। अहं काव्यं लिखितवती। अहं चौर्यं करोमि। अहं चौर्यं कृतवान्। उत्तमम्। अहं चौर्यं कृतवती। गतवान, आगतवान, उपविष्टवान, ये सब भूतकालार्थक कृदंत है। लंग लकारार्थक क्रियापदों के स्थान पर इनका प्रयोग किया जाता है। इन कृदंतों का प्रयोग करते समय पुल्लिंग पदों के आगे वान तथा स्त्रीलिंग पदों के आगे वती जोड़ेंगे। अहं गच्छामि। अहं अद्य गच्छामि। श्वः गमिष्यामि। श्वः गमिष्यामि। गच्छामि, गमिष्यामि। अहं पठामि। अद्य पठामि। पठिष्यामि। श्वः पठिष्यामि। पठामि, पठिष्यामि। गच्छामि, गमिष्यामि। पिबामि, पास्यामि। पिबामि, पास्यामि। क्रीडामि, क्रीडिष्यामि। वदामि, वदिष्यामि। लिखामि, लिखिष्यामि। लेखिष्यामि। वदन्तु। लेखिष्यामि। अहं श्वः काव्यं लेखिष्यामि। अहं श्वः चेन्नैनगरं गमिष्यामि। अहं श्वः दूरदर्शनं द्रक्ष्यामि। द्रक्ष्यामि। पश्यामि, द्रक्ष्यामि। वदन्तु। द्रक्ष्यामि। अहं गमिष्यामि। मञ्जुनाथः गमिष्यति। मञ्जुनाथः गमिष्यति। वेदावती गमिष्यति। वेदावती गमिष्यति। अहं गमिष्यामि। भवन्तः किं किं करिष्यन्ति? वदन्तु। अहं पत्रं लेखिष्यामि। उत्तमम्। अहं क्रीडां क्रीडिष्यामि। अहं क्षीरं पास्यामि। अहं क्षीरं पास्यामि। उत्तमम्। अहं ग्रन्थं पठिष्यामि। अहं चित्रं द्रक्ष्यामि। अहं चित्रं द्रक्ष्यामि। अहं चित्रं द्रक्ष्यामि। उत्तमम्। अहं कार्यं करिष्यामि। अहम् एकवचनं वदामि। भवन्तः बहुवचनं वदन्तु। अहं ग्रन्थं पठिष्यामि। वयं ग्रन्थं पठिष्यामः। अहं काव्यं लेखिष्यामि। वयं काव्यं लेखिष्यामः। अहं संस्कृतं ज्ञास्यामि। वयं संस्कृतं ज्ञास्यामः। अहं वस्त्रं नेष्यामि। वयं वस्त्रं नेष्यामः। गमिष्यति, पठिष्यति, करिष्यति, ये सब भविष्य कालार्थक क्रियापद है। उत्तिष्ठतु। तस्य नाम यतीशः। तस्य नाम किम्? तस्य नाम यतीशः। यतीश उपविशतु। तस्य नाम यतीशः। अहं संबोधनं करोमि। यतीश उपविशतु वदामि। यतीश उपविशतु। यतीश उपविशतु। अहम् एकं नाम वदामि। भवन्तः तस्य संबोधनरूपं कृत्वा उपविशतु इति योजयन्तु। तस्य नाम राजेन्द्रः। राजेन्द्र उपविशतु। तस्य नाम श्रीधरः। श्रीधरः उपविशतु। अंबिके उत्तिष्ठतु। तस्याः नाम अंबिका। अहं संबोधनं करोमि। अंबिके उत्तिष्ठतु। अंबिके उपविशतु।
अंबिका अंबिके उपविशतु। किं वदन्ति? अनिता उपविशतु। गते शोकं न कुर्वीत, गते शोकं न कुर्वीत, भविष्यं नैव चिन्तयेत्। वर्तमानेषु कालेषु वर्तमानेषु कालेषु वर्तयन्ति विचक्षणाः। गते शोकं न कुर्वीत, भविष्यं नैव चिन्तयेत्। वर्तमानेषु कालेषु वर्तयन्ति विचक्षणाः। वर्तयन्ति विचक्षणाः, वर्तयन्ति विचक्षणाः। वर्तयन्ति विचक्षणाः। वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवम् अस्ति, गते शोकं न कुर्वीत। नाम गतविषये प्रवृत्तविषये दुःखं न करणीयम्। तथैव भविष्ये अपि स्वप्नः न द्रष्टव्यः। भविष्ये एवं भविष्यति, एवं करिष्यामि इति स्वप्नः अपि न द्रष्टव्यः, दुःखमपि न करणीयम्। भूते यत् प्रवृत्तमस्ति, पूर्वं यत् प्रवृत्तमस्ति तत्र दुःखमपि न करणीयम्, अग्रे यद् भविष्यति तस्य स्वप्नः अपि न द्रष्टव्यः। वर्तमानकाले एव व्यवहरणीयम्, वर्तमानकाले एव स्थातव्यम्। तस्मिन् विषये एव यत् करणीयं यत् न करणीयं तद्विषये चिन्तनीयम्। एवं विचक्षणः नाम बुद्धिमान, बुद्धिमन्तः एवं कुर्वन्ति। इसका तात्पर्य है जो बीत गया उसके लिए शोक नहीं करना चाहिए, जो होने वाला है उसके लिए चिंता करना भी व्यर्थ है। इसीलिए बुद्धिमान मनुष्य वर्तमान का ही चिंतन करके उसके अनुरूप कार्य करते हैं। काचित् वृद्धा आसीत्, तस्याः 4 पुत्राः आसन्। ते पुत्राः अतीव शूराः आसन्। माता वृद्धा सर्वदा अपि तान् मातृभूमेः विषये कथाः श्रावयति स्म। अतः ते सर्वे अपि राष्ट्रविषये अस्माकं देशविषये बहु श्रद्धालवः आसन्। एकदा देशस्य उपरि शत्रूणाम् आक्रमणं भवति। तदा सर्वस्मिन् गृहे अपि एकैकः युद्धार्थं गच्छति। तदा वृद्धा माता प्रथमपुत्रम् आह्वयति, तिलकं धारयति, भवान् युद्धार्थं गच्छतु इति वदति। अनन्तरं प्रथमः पुत्रः युद्धार्थं गच्छति, तत्र शौर्येण युद्धं करोति, किन्तु वीरस्वर्गं प्राप्नोति। तदा एषा वृद्धा माता प्रथमः पुत्रः मृतः इति वार्तां शृणोति। वृद्धा माता द्वितीयपुत्रम् आह्वयति, तमपि युद्धार्थं प्रेषयति। सः अपि शौर्येण युद्धं करोति, सः अपि वीरस्वर्गं प्राप्नोति। तदा वृद्धा माता तृतीयपुत्रम् आह्वयति। तृतीयपुत्रं
आलिङ्गति प्रीत्या वदति, पुत्र भवानपि युद्धार्थं गच्छतु, देशस्य रक्षणं करोतु, अस्माकं देशस्य कर्तव्यम् अस्ति, अतः भवान् गच्छतु इति वदति। तृतीयः पुत्रः अपि युद्धार्थं गच्छति, वीरं स्वर्गं प्राप्नोति। तृतीयः पुत्रः अपि युद्धार्थं गतवान्, तत्र भीकरं युद्धं प्रवृत्तं। किञ्चित् दिनानन्तरं वार्ता आगता, तृतीयः पुत्रः अपि मृतः। तदा ग्रामस्थाः सर्वे अपि वृद्धायाः समीपम् आगतवन्तः। ते सर्वे वृद्धाम् उक्तवन्तः, मातः, भवत्याः तृतीयः पुत्रः अपि रणरङ्गे मृतः अस्ति, अतः भवती चतुर्थं पुत्रं मा प्रेषयतु। भवत्याः अन्तिम समये सः भवत्याः रक्षणार्थं, भवत्याः कर्तव्यपालनार्थम् आवश्यकः अस्ति, अतः भवती चतुर्थं पुत्रं मा प्रेषयतु इति। तदा वृद्धा माता तेषां वचनं न शृणोति। वृद्धा माता चतुर्थं पुत्रम् आह्वयति, वीरतिलकं धारयति, वदति अपि, पुत्र भवान् गच्छतु, विजयं प्राप्य आगच्छतु, अस्माकं देशस्य रक्षणम् अस्माकं कर्तव्यम्, अतः भवान् गच्छतु इति चतुर्थपुत्रम् अपि प्रेषयति। एवं रणरङ्गे भीकरं युद्धं प्रवृत्तम्। अनन्तरं वार्ता आगच्छति, चतुर्थः पुत्रः अपि मृतः अस्ति। तदा मातुः नेत्रे अश्रूणि आगच्छति। तदा ग्रामस्य अधिकारी वृद्धायाः समीपम् आगच्छति। सः मातरं वदति, भोः मातः, वयं पूर्वमेव उक्तवन्तः, भवती चतुर्थं पुत्रं मा प्रेषयतु, किन्तु भवती न श्रुतवती, चतुर्थमपि पुत्रं प्रेषितवती। वयम् इदानीं किं कुर्मः? भवती इदानीं रोदनं करोति चेत् किं प्रयोजनम् इति पृच्छति। तदा माता वदति, भोः महाशय, मम चतुर्थः पुत्रः मृतः इति रोदनं नास्ति, दुःखं नास्ति, मम मातृभूमेः रक्षणम् अवश्यं करणीयम् इति इच्छा भवति, किन्तु देशस्य रक्षणार्थं प्रेषयितुं मम पञ्चमः पुत्रः नास्ति खलु इति दुःखं भवति। एवं अस्माकं देशस्य रक्षणाय कतिचन मातरः स्वपुत्राणां बलिदानं कृतवत्यः, अत एव इदानीमपि अस्माकं देशः सुरक्षितः अस्ति। धन्यवादः। नमो नमः। नमो नमः।